श्रीगुरुभ्यो नमः। वैयाकरणभूषणसारः सुबर्थनिर्णयः। इदानीं सुप् प्रत्ययस्य धर्मी अर्थः अथवा धर्मः अर्थः अर्थात् चतुर्थी विभक्ति प्रत्ययम् यदि स्वीकुर्मः चतुर्थ्याः संप्रदानम् अर्थः अथवा संप्रदानत्वम् अर्थः इति विचारः। संप्रदानत्वम् अर्थः इति नैयायिकाः वदन्ति, संप्रदानम् अर्थः इति वैयाकरणाः वदन्ति। संप्रदानम् अर्थः इति स्वीकृते एव प्रत्ययविधायक सूत्रेषु यत् स्वारस्यं विद्यते तत् स्वारस्यं भग्नं न स्यात्। तथा यदि अंगीक्रियते तदानीं ओ அப்படி பண்ண முடியுமா? स्वारस्य भंगः इति एकः हेतुः उक्तः। तदनन्तरं कर्मार्थककृत् अद्धितादौ तथा दर्शनाच्च इति द्वितीयः हेतुः। कर्मार्थककृत् प्रत्ययः विद्यते, तत्र कृत्प्रत्ययस्य कर्म एव अर्थः इति त्वयापि अङ्गीकर्तव्यं। कर्मत्वम् अर्थः इति नाङ्गीकर्तुं शक्यते। कुत्र इत्युक्ते मया कृतः ग्रन्थः, पठितः ग्रन्थः इत्यादौ कृतः ग्रन्थः इति उच्यते। तत्र प्रत्ययार्थस्य प्रकृत्यर्थेन सह अन्वयः। तर्हि यदि धात्वर्थः तावत् पठितः इति पठ्, पठनव्यापारे कर्म एव अन्वेति न तु कर्मत्वम्। अतः तत्र श्रमः। अन्योपि कः श्रमः? तर्हि त्वया किं वक्तव्यं? लक्षणया सः कर्मपरः इति लक्षणा अङ्गीकर्तव्या। लक्षणा अङ्गीकारे गौरवं किल। यतः तव अपेक्षितः अर्थः तावत् कर्म एव न तु कर्मत्वं, परन्तु हठात् आग्रहेण कर्मत्वम् अर्थः इति अङ्गीक्रियते। तदनन्तरं लक्षणया सह प्रत्ययः कर्मपरः इति अङ्गीकर्तव्यं। किमर्थम् एवं क्लेशः? साक्षात् कर्म एव अर्थः इति स्वीक्रियताम्। तदानीमेव पठितः ग्रन्थः इत्युक्ते तत्र अस्माकं पक्षे पश्यतु, पठितः ग्रन्थः इत्यादौ तप्रत्ययस्य कर्म अर्थः पठनकर्मीभूतः कः इत्युक्ते ग्रन्थः। तयोः अभेदान्वयः। पठितः इत्यत्र कप्रत्ययार्थस्य, ग्रन्थः इति पदार्थस्य च अभेदान्वयः इति एवं कृद्विषये साधु सङ्गच्छते। तथा एव अत्र अङ्गीकर्तुं शक्यते। तद्धितविषयेपि इति उक्तं। तद्धित इति अत्र उदाहरणं नोक्तं, प्रायः एतादृशमेव। तत्र शतेन क्रीतः सत्यः पटः इति प्रयोगः विद्यते। अर्थात् शतेन क्रीतः पटः इति एकः प्रयोगः, सत्यः पटः इति अन्यः प्रयोगः। उभयोः अपि वाक्ययोः एकः एव अर्थः। कः भेदः इत्युक्ते शतेन क्रीतः पटः इत्यत्र कृदन्तपदं प्रयुज्यते। सत्यः पटः इत्यत्र तावत् तद्धितान्तं पदं प्रयुज्यते। शतेन क्रीतः पटः इत्यत्र द्वाभ्यां पदाभ्यां यः अर्थः प्राप्यते सः अर्थः सत्यः इत्यत्र एकेनैव पदेन प्राप्तः। शतेन क्रीतः इति द्वयोः पदयोः यः अर्थः तत्र शतेन इति पदेन यः अर्थः प्राप्यते तम् अर्थं सत्यः इत्यत्र शत इति प्रकृतिभागः प्रतिपादयति। सत्यः इत्यत्र शत इति प्रकृतिभागः, यत् इति प्रत्ययभागः, शत इति प्रकृतिभागस्य शतेन इत्यर्थः, य इति यत् इति प्रत्ययभागस्य क्रीत इत्यर्थः। अवगतं वा? तर्हि क्रीत इत्यत्र अर्थः कथं विद्यते? क्रीत क्रयणकर्मीभूतः, मम पक्षे तावत् क्रयणकर्मीभूतः क्रीत। तत्र यदि पश्यामः क्री इति धातुः धातुभागः इक्ता इति प्रत्ययभागः,
क्रेण्यद्रव्यविनिमये इति धातुः। एवञ्च क्री इति धातुभागः, तस्य तावत् क्रयणमर्थः, क्रयणव्यापारः। तप्रत्ययः कर्मकारकम्। एवञ्च क्रयणव्यापारे कर्मीभूतः कश्चन। एतादृशः अर्थः यत्प्रत्ययस्य। मम पक्षे तावत् शत्यः इत्युक्ते इत्यत्र शत्यः क्रयणकर्मी भूतः शतकर्णक शतेन इत्युक्तं किल। शतकर्णकं यत् क्रयणं तत्र कर्मीभूतः कश्चन। कर्मीभूतः इति सामान्यकर्मकारकं निर्दिश्यते। सः कः इति प्रश्ने तावत् ग्रन्थः, तयोः अभेदान्वयः मम पक्षे। एतत् साधु एवमेव त्वयापि अङ्गीकर्तव्यं। त्वया तत्र यत्प्रत्ययस्य कर्मत्वम् अर्थः इति क्रयणकर्मत्वम् इति अङ्गीकर्तुं शक्यते वा? अङ्गीकरणे तत्र अन्वयः न भवति। क्रयणकर्मत्वं ग्रन्थः इत्यत्र कर्मत्वस्य क्रयणेन सह अन्वयः न भवति, एकः विषयः। किञ्च कर्मत्वस्य साक्षात् समानविभक्त्यन्तयोः पदयोः अभेदेन अन्वयः किल इष्टः। सत्यः पटः समानविभक्त्यन्तं पदं, परन्तु त्वद्रीत्या यदि वक्तव्यं सत्यः इति शब्दस्य शतकर्णकक्रयणकर्मत्वम् इत्यर्थः। कर्मत्वस्य ग्रन्थेन सह अभेदान्वयः न भवति किल। अतः तत्रापि त्वया किं लक्षणा, तदनन्तरं लक्षणा अङ्गीकर्तव्या, लक्षणा अङ्गीकारे गौरवम् इत्येवं। तदपेक्षया किं वयं स्वीकुर्मः, तत्रापि कर्म एव अर्थः इति स्वीक्रियताम्। तर्हि शतकर्णकक्रयणक्रिया कर्माभिन्नः ग्रन्थः इति भवति। तर्हि कृद्विषये तद्धितविषयेपि यथा वा कर्म अर्थः इति अङ्गीक्रियते तथा अत्रापि अङ्गीक्रियतां नाम इति विभक्तिप्रत्ययानां धर्मिपरत्वे सः द्वितीयहेतुत्वेन दर्शितः। तदनन्तरं समासविषये यदि पश्यामः तदानीमपि द्वितीयाद्यर्थकबहुव्रीहौ प्राप्तोदकः इत्यादौ धर्मिवाचकत्वलाभाच्च। तत्र बहुव्रीहिः प्राप्तः प्राप्तम् उदकं यं सः प्राप्तोदकः। प्राप्तोदकः ग्रामः इति प्रयोगः। यं ग्रामं प्राप्तोदकं नगरं चेन्नैनगरम् इति स्वीक्रियताम्। प्राप्तम् उदकं यं तत् प्राप्तोदकं चेन्नैनगरं। यं चेन्नैनगरम् उदकं प्राप्तवत् विद्यते तत् चेन्नैनगरं प्राप्तोदकम् इति उच्यते। प्रथमं वृत्तिः, समासवृत्तिः कथमस्ति? प्राप्तम् उदकं यं सः इति विद्यते। प्राप्तम् इति प्रथमा विभक्त्यन्तम्, उदकम् इत्यपि प्रथमा विभक्त्यन्तं, यम् इति तावत् द्वितीया विभक्त्यन्तं। तर्हि यच्छब्दवाच्यः चेन्नैनगरं, यच्छब्दवाच्यं किमस्ति? चेन्नैनगरमस्ति। तदुपरि विभक्तिप्रत्ययः अम् इति द्वितीया विभक्तिः। द्वितीयायाः कः अर्थः तद्रीत्या? प्रथमम् अस्माकं रीत्या पश्यामः, कर्म अर्थः। तर्हि यच्छब्दवाच्यं चेन्नैनगरं कर्मकारकम् अस्ति। कस्यां क्रियायां? प्राप्तः अथवा प्राप्तम् इत्यत्र प्राप्तिक्रियायां कर्म अस्ति चेन्नैनगरम्। एवञ्च द्वितीयायाः अर्थः प्राप्तिक्रियायां कर्मकारकम् अस्ति। प्रयोगः कथं? प्राप्तम् उदकं यं तत् प्राप्तोदकं चेन्नैनगरम्। प्राप्तम् उदकं यं तत् इति व्यस्तप्रयोगः, प्राप्तोदकम् इति समस्तप्रयोगः, समासः। प्राप्तोदकं चेन्नैनगरम्। तर्हि चेन्नैनगरं प्राप्तिक्रियायां कर्म अथवा कर्मत्वं? कर्म एव। तत्र कर्मत्वं विद्यते, परन्तु तत् कर्मकारकमेव। तदुक्तरीत्या
द्वितीयायाः यदि कर्मत्वम् अर्थः इति स्वीकर्तव्यं तर्हि विग्रहावस्थायां द्वितीयायाः धर्मः अर्थः कर्मत्वम् अर्थः समास अवस्थायां तावत् कर्म स्वीक्रियते इति विरोधः भवति। वस्तुतः विग्रहस्य यः अर्थः स एव किल अर्थः समासस्यापि इष्टः। विग्रहदशायां तावत् प्राप्तम् उदकं यम् इत्यपि न भवति, यत् इति भवति। ग्रामः इत्यत्र तावत् ग्रामः पुल्लिङ्गः इति कृत्वा यम् इति भवति। नगरमिति यदि स्वीकुर्मः तर्हि नपुंसकलिङ्गं कृत्वा यत् इति वक्तव्यं भवतु, परन्तु स्पष्टार्थं वयं यम् इत्येव ब्रूमः अथवा ग्रामम् इत्येव स्वीकुर्मः। यतः यत् इत्यत्र द्वितीया न श्रूयते किल, अतः श्रमः भवति। अतः प्राप्तम् उदकं यं सः इत्यत्र यम् इत्यत्र यच्छब्दादुपरि द्वितीया विद्यते किल, तस्याः द्वितीयायाः कर्मत्वम् अर्थः। तर्हि विग्रहस्य प्राप्तिक्रिया कर्मत्वम् इति अर्थः वक्तव्यः। समासस्य तावत् प्राप्तिक्रिया कर्मकारकम् इति वक्तव्यं, विरोधः। एवञ्च तत्र त्वयापि किं स्वीकर्तव्यं, धर्मी एव अर्थः इति स्वीकर्तव्यं। तर्हि समासविषये यदि धर्मी अर्थः तर्हि अत्रापि धर्मी एव अर्थः भवतु। एवञ्च कृदन्तविषये द्वितीयायाः कर्म एव अर्थः स्वीक्रियते, तद्धितविषये समासविषये च किञ्च सूत्रस्वारस्य भङ्गः भवति। चतुर्भिः हेतुभिः सुपः कर्म एव अर्थः इति स्वीकर्तव्यं। प्राप्तोदकः इत्यादौ धर्मीवाचकत्वलाभाच्च, धर्मीवाचकत्वलाभः एकः हेतुः। पञ्चमः हेतुः कः, सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङाम् इति भाष्याच्च। सुपां कर्मादयः अपि अर्थाः। सुपां विभक्तिप्रत्ययानां सुप् विभक्तिप्रत्ययानां कर्मादयः अर्थाः, कर्मत्वादयः अर्थाः इति न उक्तं, कर्मादयः अर्थाः। एवञ्च भाष्यमपि प्रमाणं भवति। संख्या चैव तथा तिङां, संख्यापि प्रत्ययानां संख्यापि अर्थः भवति। आश्रयस्यापि प्रकृत्यैव लाभात् न विभक्तिवाच्यता, किन्तु आश्रयत्वमात्रं वाच्यं, तदेव तादात्म्येन अवच्छेदकम्। आश्रयस्यापि प्रकृत्यैव लाभात् न विभक्तिवाच्यता। पश्यतु, यदा तावत् धर्मः अर्थः स्वीक्रियते तदानीं तादृशधर्मस्य आश्रयः इति कश्चन अर्थः स्वीकर्तव्यः। कुत्र? इदानीं घटम् इति स्वीकुर्मः, घट इति प्रकृतिः, अं प्रत्ययः, अं प्रत्ययस्य कर्मत्वम् इति अर्थः। तर्हि कर्मत्वस्य आश्रयः इति अर्थबोधः आवश्यकः श्रोतुः। तर्हि विभक्तिप्रत्ययस्य आश्रयोऽपि अर्थः इति वक्तव्यं। विभक्तिप्रत्ययस्य कर्मत्वमपि अर्थः, कर्मत्व आश्रयः अपि अर्थः। एवञ्च कर्मत्वाश्रयः कः इत्युक्ते घटः, घट अभिन्नः कर्मत्वाश्रयः इत्येवं वक्तव्यम् इति केषाञ्चित् अभिप्रायः। तद्वदति। इदानीं तथा नास्ति। यतः विभक्तिप्रत्ययः धर्मीपरः अस्ति, अतः आश्रयरूपः अर्थः विभक्तिप्रत्ययस्य वाच्यः इति स्वीकरणस्य आवश्यकता एव नास्ति। आश्रयस्यापि प्रकृत्या एव लाभात्, आश्रयरूपः अर्थः प्रकृतेः एव प्राप्तः, अतः न विभक्तिवाच्यता, आश्रयः विभक्तिवाच्यः इति न अङ्गीकर्तव्यम्। इत्युक्ते केषाञ्चित् तथा मतमस्ति। यदा तावत् प्रत्ययस्य धर्मः अर्थः तदानीं तादृशधर्माश्रयत्वेन, सामान्य आश्रयत्वेन कश्चन अर्थः आवश्यकः।
अतः आश्रये अपि विभक्तिप्रत्ययस्य शक्तिः इति स्वीकर्तव्यम् इति केषांचित् वादः। प्रकृते तथा न, आश्रयरूपः अपि अर्थः कस्मात् प्राप्यते, प्रकृत्या एव प्राप्यते। किं वदति यदा शक्तिवादपक्षम् अवलम्ब्य आह आश्रयस्यापि इति। आश्रयत्वेन भानं तु असिद्धमेव इति भावः। आश्रयत्वमात्रमिति द्वितीया तृतीया सप्तमीनाम् इति शेषः। मात्रपदेन आश्रयव्यवच्छेदः। सत्यं, द्वितीया तृतीया सप्तमीनां विषये विभक्तिप्रत्ययानां विषये आश्रयत्वम् अर्थत्वेन स्वीकर्तव्यम्, अन्यत् न इति। तदेव च तादात्म्येन अवच्छेदकम्। ननु आश्रयत्वस्य शक्यत्वे आश्रयत्वं शक्यतावच्छेदकं वाच्यम्। तच्च आश्रयत्व इतर आवृत्तित्वघटितत्वात् गुरु इति शक्यतावच्छेदकगौरवम् एव एतस्मिन् कल्पे दोषः इत्यतः आह। तदेव आश्रयत्वमेव एवकारेण निरुक्त आश्रयत्वत्व व्युदासः तस्य अखण्डत्वस्य उपपादितत्वात् नानाव्यक्तिविशेषकशक्तिग्रहः एव स्वेतरधर्मस्य अवच्छेदकत्वाक्षेपणात् इति भावः। कर्तृतृतीयायाः आश्रयमात्र अर्थकत्वात् आह कर्ण इति। इदानीम् आश्रयोवधिरुद्देश्यः इति उक्तं किल। आरम्भे कारिका कथमस्ति, आश्रयोवधिरुद्देश्य सम्बन्धशक्तिरेव वा इति उक्तं किल। द्वितीया तृतीया सप्तमीनाम् आश्रयः अर्थः। द्वितीया तृतीया एवञ्च मूले किन्तु आश्रयत्वमात्रम् इति यद्यपि सामान्यतया उक्तं, सर्वासां विभक्तीनां विषये इति न चिन्तनीयम्, अपि तु द्वितीया तृतीया सप्तमी विषये एव। एवं रीत्या सर्वासामपि विभक्तीनां धर्मी एव अर्थः, धर्मः न अर्थः इति एवं रीत्या प्रतिपादितं। तत्र प्रकृते पञ्चहेतवः निर्दिष्टाः। तावता अयं विषयः समाप्तः। तदनन्तरम् आरम्भे किमुक्तं, कारिकायाम् आश्रयः अर्थः इति उक्तं किल। द्वितीया तृतीया सप्तमीनाम् आश्रयः अर्थः। सामान्यतया आश्रयः अर्थः, परन्तु द्वितीयायाः यः अर्थः आश्रयः, सः कस्य आश्रयः इत्युक्ते सः फलस्य आश्रयः भवति। तृतीयायाः यः अर्थः आश्रयः, सः तावत् व्यापारस्य आश्रयः भवति। व्यापारस्य। सप्तम्याः यः अर्थः आश्रयः, सः तावत् कर्तृकर्मद्वारा तन्निष्ठक्रियायाः व्यापारस्य आश्रयः भवति। सामान्यतया आश्रयः अर्थः त्रयाणामपि यद्यपि स्वीक्रियते, तथापि सर्वेपि आश्रयाः भिन्नभिन्नरूपाः, न तु एकरूपाः। यदा आश्रयः द्वितीयावाच्यः भवति तदानीं सः फलाश्रयः। यदा आश्रयः तृतीयायाः वाच्यः भवति तदानीं सः व्यापारस्य आश्रयः। एवं तत्र भेदः विद्यते। तथा अस्माभिः इदानीं पुनः अवधेयम्। एवं च अस्माकं संशयः स्यात्, द्वितीयायाः आश्रयः अर्थः अथवा कर्म अर्थः इति। एवं पृष्टे किम् उत्तरं? द्वयमपि समानम् इत्येव वक्तव्यं। द्वितीयायाः आश्रयः अर्थः इत्युक्ते फलस्य आश्रयः इति अङ्गीकृतं। फलाश्रयः एव कर्म।
तर्हि द्वितीयायाः अर्थः कर्म इत्युक्ते द्वितीयायाः अर्थः फलाश्रयः इत्युक्ते अपि अर्थः समानः एव। अवगतं वा? एवं तत्र विधि। एवञ्च तत्र सर्वत्र धर्मी एव अर्थः, आश्रयः इति पक्षेपि धर्मी एव अर्थः इति स्वीकृतम्। तदनन्तरं तस्यामेव कारिकायाम् अन्ते अन्यः पक्षः उक्तः, आश्रयोवधिरुद्देश्यः सम्बन्धः शक्तिरेव वा इति पक्षः। एवञ्च शक्तिः एव अर्थः इति अन्यः पक्षः। शक्तिः नाम धर्मः इति स्वीक्रियताम्, अथवा आश्रयः अर्थः इति पक्षः विद्यते किल, तत्र शक्तिः आश्रयत्वम्, आश्रयत्वं शक्तिः, आश्रयः तादृशशक्तिविशिष्टः। एवञ्च तस्य पक्षस्य उपक्रमः अत्र अवतारिका क्रियते, पूर्वपक्षस्य अस्य च सम्बन्धः नास्ति। इदानीं शक्तिः एव वा, शक्तिरेव वा इति पक्षः विद्यते, तस्य पक्षस्य अवतारिका। आश्रयस्यापि प्रकृत्यैव न लाभात् न विभक्तिवाच्यता। आश्रयः अर्थः धर्मी अर्थः इति एतावत् पर्यन्तं त्वया उक्तं किल, तन्मास्तु। किं कारणम्? आश्रयः प्रकृतेः एव लभ्यते, धर्मी प्रकृतेः एव लभ्यते। एवञ्च यः अर्थः शब्दान्तरेण प्राप्यते तस्मिन् अर्थे विचार्यमानशब्दस्य शक्तिकल्पनं तावत् गौरवम् अनन्यलभ्यः शब्दार्थः। आश्रयस्यापि प्रकृत्या एव लाभात् इत्युक्ते आश्रयरूपः अर्थः प्रकृतिभागात् लभ्यते, ज्ञायते, अतः न विभक्तिवाच्यता। आश्रयः विभक्तिप्रत्ययस्य वाच्यः नास्ति इति अङ्गीकर्तव्यम्। तर्हि विभक्तिप्रत्ययस्य कः अर्थः? किन्तु आश्रयत्वमात्रं वाच्यम्। आश्रयत्वम् इत्युक्ते धर्मः अर्थः इति स्वीक्रियताम्। तर्हि विभक्तिप्रत्ययस्य कः अर्थः? आश्रयत्वम् अर्थः। इदानीं कश्चन संशयः आगतः। यदा यदा कस्यचित् शब्दस्य व्यक्तिरूपः अर्थः स्वीक्रियते तदानीं जातिः अवच्छेदिका भवति। इदानीं घटशब्दस्य यदा घटव्यक्तिः अर्थः भवति तदानीं तादृशघटव्यक्तिः कथं भवति इत्युक्ते घटत्व अवच्छिन्ना भवति। एवञ्च तत्र जातिः यः शक्यः विद्यते तस्य धर्मः एव किं भवति? अवच्छेदकः भवति। एवं किल सर्वत्र अनुभूतं। तर्हि प्रकृते विभक्तिप्रत्ययस्य आश्रयत्वं यदि अर्थः, तर्हि आश्रयत्वं केन अवच्छिन्नं भवेत् इत्युक्ते आश्रयत्वत्वेन अवच्छिन्नं भवेत्। अवगतं वा? तर्हि प्रकृते आश्रयत्वत्वावच्छिन्नम् आश्रयत्वं विभक्तिवाच्यमिति अङ्गीकर्तव्यं किम् इति प्रश्ने वदति न आश्रयत्वत्वमिति पृथक् किञ्चित् नाङ्गीकर्तव्यम्। एतदेव तत्र अखण्डधर्मत्वेन अङ्गीक्रियते। आश्रयत्वम् इति अखण्डधर्मत्वेन अङ्गीक्रियते। किं कारणम् इत्युक्ते तत्र गौरवं भवति। आश्रयत्वत्वम् अवच्छेदकम् इत्युक्ते यत् अवच्छेदकं तत् इतर आवृत्ति स्यात्। एवञ्च इतर आवृत्ति घटत्वं घटस्य अवच्छेदकम् इत्युक्ते घटत्वम् अन्यत्र कुत्रापि न स्यात् किल। यत् अन्यत्र कुत्रापि न स्यात् तदेव अवच्छेदकं भवितुमर्हति। तद्वत् आश्रयत्वत्वम् अवच्छेदकमिति अङ्गीकारे एतच्च आश्रयत्वत्वं कथं स्यात् इत्युक्ते इतर आवृत्ति स्यात् इति अङ्गीकर्तव्यं। तर्हि तत् गौरवं भवति। अतः एते किं वदन्ति? आश्रयत्वम् इत्येव प्रत्ययस्य अर्थः, तच्च अखण्डो उपाधिरूपं भवति। एतादृश तदेव च तादात्म्येन अवच्छेदकम्
एतदेव तादात्म्यसम्बन्धेन अवच्छेदकं भवति अतः अन्यदवच्छेदकं नाङ्गीकर्तव्यं भवतु। इदानीं कः अर्थः सम्पन्नः इत्युक्ते विभक्तिप्रत्ययस्य आश्रयत्वम् अर्थः इति अङ्गीकृतम्। कासां विभक्तीनाम् इत्युक्ते किमुक्तं द्वितीया तृतीया सप्तमीनाम् इति व्याख्याने उक्तं वा? द्वितीया तृतीया सप्तमीनाम् इति शेषः। यतः तेषामेव आश्रयः अर्थः इति पूर्वं विचारः कृतः, अतः आश्रयत्वम् इत्युक्ते द्वितीया तृतीया सप्तमीनाम् इति अङ्गीकर्तव्यं। तत्र विशिष्य एतेषां त्रयाणां मध्ये पृथक् पृथक् वाच्यभेदः अस्ति वा इत्युक्ते विद्यते इति तद् विवृणोति। इदानीं किं शक्तिरेव इति पक्ष अङ्गीकारार्थम् एतत् सर्वं। करणतृतीयायाश्च व्यापारोऽपि अपि शब्दः करणतृतीया बाणेन इति विद्यते। तर्हि टा प्रत्ययस्य आश्रयत्वम् अर्थः, व्यापारः अपि अर्थः। बाण इति प्रकृतिः विद्यते। एवञ्च आश्रयत्वावच्छिन्नः बाणः इत्युक्ते आश्रयत्वावच्छिन्नः बाणः आश्रयरूपः एव। कस्य आश्रयः इत्युक्ते व्यापारस्य आश्रयः इति अर्थः अस्माकम् इष्टः बाणेन इत्यत्र। एवञ्च तत्र तृतीयायाः व्यापारोऽपि अर्थः आश्रयत्वमपि अर्थः इति स्वीकर्तव्यं। कुत्र? तृतीयाविषये। करणतृतीयायाश्च व्यापारोऽपि। कर्तृतृतीयायाः इति किमर्थं न उक्तम् इत्युक्ते कर्तरि तृतीया विद्यते किल, तत्र आश्रयत्वं न अर्थः, अपि तु आश्रयः एव सः। कर्तरि तृतीया रामेण इति वदामः, स एव आश्रयः विद्यते। अतः कर्तृतृतीयायाः कर्तृतृतीया विषये आश्रयत्वं व्यापारः इति द्वौ अर्थौ न इति बोधनार्थं किम् उक्तं? करणतृतीयायाश्च व्यापारोऽपि। एवञ्च करणतृतीया विषये आश्रयत्वं व्यापारः इति द्वौ अर्थौ कस्य? सुप् प्रत्ययस्य। पञ्चम्याः विभागमात्रम् अर्थः। पञ्चमी विद्यते, तत्र विभागः एव अर्थः, अपि तु आश्रयत्वं न अर्थः। अवगतं वा? प्रथमं तावत् सामान्यतया उक्तं। सामान्यतया तस्य कः अभिप्रायः इत्युक्ते सुप् प्रत्ययस्य सर्वासामपि सुप् विभक्तीनाम् इत्युक्ते द्वितीया तृतीया सप्तमीनां त्रयाणामपि आश्रयत्वम् अर्थः इति अङ्गीकारपरः न, अपि तु द्वितीया तृतीया सप्तमी विषये आश्रयरूपः अर्थः प्रकृत्या लभ्यते। एवञ्च सामान्यतया आश्रयत्वरूपस्य अर्थस्य प्राप्तिः इति वदामि। तत्रापि तृतीया विषये एव आश्रयत्वं व्यापारः इति द्वौ अर्थौ। पञ्चमी विषये तावत् विभागः एव अर्थः। चतुर्थी विषये अपि उद्देश्यत्वम् एव अर्थः, आश्रयत्वं नार्थः। एवञ्च किमायातं कुत्र पर्यवसनम् इत्युक्ते द्वितीया विभक्ति विषये तृतीया विभक्ति विषये आश्रयत्वं तद्वत् व्यापारः इति द्वौ अर्थौ। पञ्चम्याः विषये विभागः एव अर्थः, आश्रयत्वं न अर्थः। चतुर्थ्याः विषये उद्देश्यत्वम् अर्थः, आश्रयत्वं नार्थः। अतएव आकृत्य अधिकरणमपि न विरुध्यते इत्यभिप्राय। एवम् अङ्गीकारे एव आकृत्य अधिकरणेन सह विरोधः न भवति। किम् अङ्गीकृतम् अत्र इत्युक्ते धर्मः एव अत्र अर्थत्वेन स्वीकृतः। करणविषये आश्रयत्वं धर्मः, अन्यः व्यापारः। चतुर्थी विषये तावत् पञ्चमी विषये तावत् विभागः अर्थः, आश्रयरूपार्थः न अङ्गीक्रियते। अस्माभिः वैयाकरणैः पूर्वपक्षः न इतः पूर्वं यः पक्षः तस्मिन् आश्रयः अर्थः इति अङ्गीकृतं, तथा अत्र नास्ति। क्वचित् विभागः अर्थः, क्वचित् व्यापारः अर्थः, क्वचित् उद्देश्यमर्थः, क्वचित् उद्देश्यत्वम् अर्थः। उद्देश्यम् अर्थः इत्युक्ते अस्माकम् आश्रयः अर्थः इति स्यात्। अतः क्वचित् उद्देश्यत्वम् अर्थः, व्यापारः अर्थः, तद्वत् विभागः अर्थः। तृतीया विषये आश्रयत्वम् इति अर्थः। एवमस्ति।
विभागः इति धर्ममिति स्वीकुर्मः। सत्यं, विभागः धर्मः एव, विभागविशिष्टः एव विभक्तः यः विद्यते अथवा विभागविशिष्टः यः विद्यते स एव धर्मी स्यात्, अवधिः। एवञ्च आश्रयत्वम् इति करणतृतीयायाः आश्रयत्वम् अर्थः। करणतृतीयायाः आश्रयत्वं व्यापारः इति द्वौ अर्थौ। पञ्चम्याः तावत् विभागः एव अर्थः इत्युक्ते धर्मः एव अर्थः। चतुर्थ्याः उद्देश्यत्वम् अर्थः इत्युक्ते धर्मः एव अर्थः। एवञ्च धर्मरूपार्थस्य स्वीकारादेव आकृत्यधिकरणं सङ्गच्छते। आकृत्यधिकरणं तावत् समीचीनः भवति अथवा तस्य भवन्मतस्य च विरोधः भवति इति उक्तम्। अतः किं कर्तव्यं? शक्तिः एव अङ्गीक्रियताम्। शक्तिः इत्युक्ते द्वितीयायाः कर्मत्वम् अर्थः, तृतीयायाः करणत्वम् अर्थः इत्येवं वक्तव्यम्। आकृत्यधिकरणविरोधः नाम कः? आकृत्यधिकरणे किम् उक्तम् इति चेत् अत्र संक्षिप्य दर्पणे उक्तमस्ति, तथैव पाठयामि। आकृत्यधिकरणं तावत् मीमांसाशास्त्रे विद्यमानम् अधिकरणं। किम् अस्ति तत्र? तस्य सारः शक्तिग्रहे जातिव्यक्तयोः उभयोः भानाविशेषेपि जातिरेव शक्या इति कश्चन किं वदति? शक्तिग्रहः भवति। शक्तिग्रहस्थले जातिव्यक्तयोः उभयोः अपि भानं भवति। उभयोः अपि अविशेषेण निर्विशेषेण सामान्यतया उभयोः अपि बोधः भवति इति वदति। कुत्र? शक्तिग्रहः नाम शिशुः अस्ति, शिशोः शक्तिग्रहः भवति इति स्वीकुर्मः। शिशोः एव शक्तिग्रहः इति न, अस्माकमपि भवति। केवलं तादृश उदाहरणं स्वीकृत्य एव वयं पाठयामः, अतः तद् उक्तवान्। प्रयोजकवृद्धः गाम् इति वदति, गामानय गाम् इति वदति। प्रयोज्यवृद्धः यः कनिष्ठः विद्यते सः तावत् गोपदार्थम् आनयति। तर्हि शिशोः ज्ञाने के पदार्थाः विषयत्वेन सन्ति इत्युक्ते गोशब्दः अपि अस्ति, गोव्यक्तिः अपि अस्ति, गोत्वजातिः अपि। एवञ्च गो तत्र शक्तिग्रहः, एवञ्च गो इति शब्दस्य अनयोश्च सम्बन्धः विद्यते इति गृह्णाति। अयमेव शक्तिग्रहः इत्युच्यते। एवञ्च शक्तिग्रहस्थले जातिव्यक्त्योः उभयोः अपि भानं समानमेव अस्ति। अयं शिशुः गोत्वजातिं त्यक्त्वा गोव्यक्तिमेव गृह्णाति इति न, गोव्यक्तिं त्यक्त्वा गोत्वजातिमेव गृह्णाति इति न। एवञ्च यद्यपि उभयोः अन्वयः विद्यते शक्तिग्रहे, तथापि तस्य शब्दस्य जातौ एव शक्तिः इत्येव स्वीकर्तव्यम्। यद्यपि गवर्नर् आगच्छति, तेन सहैव तस्य PA अपि आगच्छति, सर्वत्र PA इत्यस्य सम्बन्धः विद्यते इति कारणात् PA विद्यते किल, तस्यैव प्राधान्यमिति नैव वक्तुं शक्नुमः। तद्वत् यद्यपि उभयोः सम्बन्धः विद्यते, अविशेषेण भानं विद्यते, तथापि शक्तिः एव शक्या इति स्वीकर्तव्यम्। शक्तिग्रहे जातिव्यक्त्योरुभयोर्भाना विशेषेपि जातिरेव शक्या। किं कारणम् एवम्? उभावपि समानतया एव गच्छतः, समानतया एव आगच्छतः। तर्हि अयं गवर्नर् इति तस्यैव प्राधान्यम्, अन्यस्य प्राधान्यं नास्ति इति कथं वक्तुं शक्यते इत्युक्ते वदति नागृहीता विशेषणा बुद्धिः इति कश्चन न्यायः विद्यते किल। विशेष्यस्य ज्ञानं विशेषणज्ञानं विना नैव सम्भवति। इदानीं तत्र गोव्यक्तिं स्वीकरोति किल, गोव्यक्तिस्वीकरणं नाम बुद्धौ स्वीकरणं। गोव्यक्तिस्वीकरणवेलायां तां गोव्यक्तिम् इतरव्यक्तिभ्यः भिन्नत्वेन एव स्वीकरोति किल। तर्हि इतरव्यक्तिभ्यः इयं व्यक्तिः भिन्ना इति तादृशभेदं किं जनयति? गोत्वजातिः एव जनयति। एवञ्च गोत्वजातिग्रहं विना गोव्यक्तिग्रहः न सम्भवति। अतः
यद्यपि शक्तिग्रहे उभयोः भानम् अस्ति तथापि नागृहीतविशेषणन्यायेन जातिः एव तयोर्मध्ये प्रधाना विद्यते अतः विशेषणं जातं सत्यं जातिः एव विशेषणं किल प्रधान्यं विशेषणं इदानीं गोव्यक्तिं यः गोव्यक्तिः एव प्रधानः इति वदति तत्पक्षे एवं वक्तव्यं यदा इयं गोव्यक्तिः कथम् इयं गोव्यक्तिः इति ज्ञातुं शक्यते यतः अत्र गोत्वजातिः अवच्छेदिका विद्यते एवञ्च गोत्वजातिः एव अत्र विशेषणं विद्यते गोव्यक्तिः विशेष्यं तर्हि यावत्पर्यन्तं विशेष्यज्ञानं नास्ति विशेषणज्ञानं नास्ति तावत्पर्यन्तम् अस्य विशेष्यत्वेन अवगमः नैव सिद्ध्यति इति कारणात् विशेषणं प्रधानमिति कारणात् विशेषणं वस्तुतः अप्रधानं तथापि विशेषणं विना विशेष्यस्य विशेष्यत्वेन ग्रहणं न भवति इति कारणात् विशेषणे एव शब्दस्य शक्तिः अङ्गीकर्तव्या तथा किमर्थं कुഴപ്പം तत्र एव शक्तिः अस्माभिः अङ्गीकर्तव्या अदावद् प्रधान अप्रधान शब्दं இருக்கா प्रधान अप्रधान शब्द व्यवहारः तत्तत् सन्दर्भानुरोधेन एव एकः पदार्थः सर्वदा प्रधानः भवति इति न अस्माकम् उद्देश्यत्वेन यत् अस्ति तद् भिन्नं सर्वं विशेषणं भवति एवमेव विशेष्यं नाभिधा गच्छेत् इति अन्यः न्यायः अभिधा विशेष्यं न गच्छेत् अभिधा व्यापारः विशेष्यं प्रति न गच्छति अपितु विशेषणं प्रत्येव गच्छति इति द्वाभ्यां न्यायाभ्यां जातौ एव शक्तिः स्वीकर्तव्या तदनन्तरम् एवं कुत्र अस्ति आकृत्यधिकरणं व्यक्तिशक्तो व्यभिचारः यदि गो शब्दस्य इदानीन्तन गोव्यक्तेश्च सम्बन्धः अस्ति इति शक्तिः तथा गृह्यते तर्हि द्वितीयदिने अन्यां गोव्यक्तिं दृष्ट्वा गौः इति निर्देष्टुमयं शिशुः नैव शक्नोति यतः सा गौः तावत् इदानीं नास्ति व्यभिचरिता विद्यते तर्हि अन्यां गोव्यक्तिं दृष्ट्वा गौः इति कथनं तावत् नैव सम्भवति व्यक्तिशक्तो व्यभिचारः किं कारणं तासाम् आनन्त्यात् आनन्त्यं विद्यते अतः प्रतिदिनम् अस्माकं शक्तिग्रहः एव स्यात् ह्यः एकां गां दृष्टवान् तर्हि मम पितृसमीपे अयं कः इति प्रष्टव्यं सः गौः इति वदेत् द्वितीयदिनेपि अहम् एवमेव पृच्छेयं किमिति अयं कः इति सः पुनः द्वितीयाम् अन्यां व्यक्तिं तावत् गौः इति वदेत् अस्माकं जीवनपर्यन्तम् एवमेव कथा प्रचलिष्यति कदापि विविध व्यक्तिविषये तावत् कदापि शाब्दबोधः एव न भवेत् प्रतिदिनं शक्तिग्रहः एव स्यात् आनन्त्याच्च इति तत्र सिद्धान्तिताम् इति कुत्र सिद्धान्तितम् आकृत्यधिकरणे सिद्धान्तितं तत्र आकृतिः नाम जातिः जातिप्रत्यया अधिकरणम् एवं च विभक्तिप्रत्ययस्य धर्मिप्रत्यया यदि अर्थः विभक्तिप्रत्ययस्य धर्मी एव अर्थः इति यदि स्वीक्रियते तर्हि तदधिकरणविरोधः इति कृत्वा पक्षान्तरम् आरब्धवान् वैयाकरणः एव शक्तिरेव वा इति अस्मिन् पक्षे पूर्वम् उक्तवत् कर्मत्वं सम्प्रदानत्वं ते अर्थाः इति इदानीम् अस्माभिः ये दोषाः प्रदर्शिताः ते सर्वेपि दोषाः इदानीम् आगच्छेयुः तेषां दोषाणां तावत् किं निराकरणम् इतः परं कर्तव्यम् षण्णामपि इति शेषः षण्णामपि विभक्तिप्रत्ययानां शक्तिः एव अर्थः सम्बन्धं त्यक्त्वा यदि पश्यामः तर्हि षड्विभक्तयः सन्ति किल सर्वासामपि विभक्तिप्रत्ययानां कर्तृत्वमर्थः करणत्वमर्थः सम्प्रदानत्वमर्थः इत्येवं रीत्या स्वीकर्तव्यम् शेषे षष्ठी इति सूत्रात् तस्याः सम्बन्धमात्रं वाच्यं कारकषष्ट्यास्तु शक्तिरेव इत्यलम् शेषे षष्ठी इति विद्यमानत्वात् तत्र साक्षादेव विद्यते एवञ्च तस्याः सम्बन्धः अर्थः सम्बन्धमात्रम् अर्थः कारकषष्ट्यास्तु शक्तिरेव कारकषष्ठी विद्यते सापि षष्ठी एव
शेषे षष्ठी इति तावत् शेषार्थे आगता, कारकषष्ठी तावत् कर्तरि कर्मणि, अतः तत्र तावत् शक्तिः अर्थः, कर्मत्वम् अर्थः, अपां स्रष्टा षष्ठी विद्यते, कर्मत्वम् अर्थः, वज्रस्य जगतः स्रष्टा, कर्तरि षष्ठी किं कृतिः, कृष्णस्य कृतिः इति विद्यते, तत्र कर्तृत्वम् अर्थः षष्ठ्याः, राज्ञः पुरुषः इत्यत्र तावत् षष्ठ्याः सम्बन्धः अर्थः एवं इत्यालं सप्तमी इति उक्तवान्। ततः परं विचारः प्रचलिष्यति। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यो शब्दविद्यासम्प्रदायकृतिभ्यो वंशऋषिभ्यो महद्भ्यो गुरुभ्यः